प्रमुच्यते सपापीयान् भवति सहस्रावर्तनात् यं काममधीते तन्तमनेन साधयेत् अनेन गणपतिमभिषिञ्चति सवाङ्मे भवति प्रमुच्यते महापापात् प्रमुच्यते महाप्रत्यवायात् प्रमुच्यते स सर्वविद् भवति य एवं वेद इत्युपनिषत् विश्वरूपा बृहति चित्रभानुः सानो यज्ञस्य सुविते दधातु यथा जीवेम शरदसाग्ने तनुवं विप्रयस्वास्मभ्यञ्च सौभगमायजस्व गोभिर्जुष्टमयुजो निषिक्तं तवे शरदरोजना व्यख्यन्महिषस्सुवः यत्वा गृद्धः परस्त्वोद्दीपयामसि यत्ते मन्युपरोक्तस्य पृथिवीमनुदध्वसे आदित्या विश्वे तद्देवा वसवः कथमाकाया सा सत्येत्यमृतेति वसिष्ठः अनन्तो यत्र धीरा मनसा वाचमक्रता अत्र सखायः सख्यानुजानते भद्रेषाम् लक्ष्मीर्निहिताधिवाची सहस्रशीर्षं देवं नित्यं विश्वं नारायणगुं हरिं विश्वमेवेदं